गोरोसोक्ता सलिदाहुसेत्वा सर्वे ग्रहा शान्तिकरा भवन्तु। ओम अधिदेवता प्रत्यक्ष पंचलो 10 9 10 देवताभ्यो नमः। 9 सुपारी रखी सब जगह के पूर्ण कर दीजिए। ओम नवग्रह देवताभ्यो नमः। ध्यायो ध्यानं समर्पयामि। अपने कुल देवी को ध्यान करेंगे। भगवती को ओम जयंती मंगला काली भद्रकाली कृपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। ओम महाकाली महालक्ष्मी महासरस्वती दुर्गा देव्यै नमः। ध्यायो ध्यानं समर्पयामि। सरस्वती जी को ध्यान करेंगे। ओम घंटा सूर्य हलानि शंख चक्रं धनु सायकम हस्ताब्जे ददतीं धनादिवृषा सीता सतुल्ल प्रभाम गौरी तेह समुद्भवान्ति जगदामाधारभूतान् पूर्वामत्त सरस्वती मधुभजे शुम्भादिदेत्यानिदं पूर्वसः सरस्वती नमः। ध्यायो ध्यानं समर्पया। सामने छोड़ दीजिए, वहां पर चावल छोड़ेंगे। ओम मनो ज्योति जुतता माजसा बृहस्पति मानदानो ददातो विश्वे देवासयमाद कलश को टच कर लीजिए। ओम अस्य प्राणापतिष्ठन्तु अस्य प्राणासनन्तु जा अस्य देवात्माचार्य मान थाली में टच कर लीजिए। ओम अस्य प्राणापतिष्ठन्तु अस्य प्राणाक्षरन्तु जा अस्य देवात्माचार्य। 4 4 चम्मच जल छोड़ेंगे। गणेश जी लक्ष्मी जी। ओम एतावान स महिमातो जायान च पुरुषः पादो स विश्वा भूतानि त्रिपाद सामृतं दिवि त्रिपादो धौदय पुरुषः पादो सेह भवतुनः ततो विपर्वक्रामशासनानसनयभि ततो विराट जायत विराजो अधिपुरुषः स जातो अतरच तपस्या भूमिमथो पुरः तस्माद्दिना सर्वतः संभृतं मृतदाजम्म पशुस्ताञ्च त्रेवाव्यानारण्याग्राम्यस्य तस्माद्दिना सर्वतः संभृतं मृतदाजम्म पशुस्ताञ्च त्रेवाव्यानारण्याग्राम्यस्य। फूल के द्वारा 4 बार जल का छींटा ऊपर भी लगा दीजिए। ओम पाद्योपाद्यम समर्पयामि, हस्तार्घ्यम समर्पयामि, मुखयाचन समर्पयामि, सर्वांगे स्नानं समर्पयामि, शुद्धोदक स्नानं समर्पयामि, अथ पंचामृत स्नानम। ओम पंचनद्यः सरस्वतीमपि सस्रोतसः। 4 4 चम्मच भर के फिर छोड़ेंगे। ओम पंचनद्यः सरस्वतीमपि सस्रोतसः सरस्वती तु पंचधा सो देशे भवसरिता। ओम ऊच्च मे सोनिताश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सविश्च मे सपीति च मे तिष्ठि च मे वृष्टि च मे जयतं च मे और बीजं च मे जितेन कल्पन्ताम। ओम गुरुसा श्री गणेशाय नमः। श्री महालक्ष्मी नमः। ओम षोडश मातृका देवे नवग्रह देवताभ्यो नमः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं, पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। फिर 2 2 चम्मच जल फिर छोड़ेंगे चम्मच से।